ദശകം ഇരുപത്തിമൂന്ന് സുഗ്രീവ സഖ്യം സ്വന്തം സഹോദരനായ ബാലിയാൽ നാടുകടത്തപ്പെട്ട പത്നിവിരഹിയായി കഴിയുന്ന സുഗ്രീവന്റെ നിർദ്ദേശപ്രകാരം ഹനുമാൻ വേഷപ്രച്ഛനനായി രാമലക്ഷ്മണന്മാരെ സമീപിച്ച് അവരുടെ പരമാർത്ഥമറിഞ്ഞ് സുഗ്രീവന്റെ ദുരവസ്ഥ അവരെ അറിയിച്ചു ബാലിവധത്തിൽ സുഗ്രീവനെ സഹായിക്കാമെന്ന് ശ്രീരാമനും സീതാന്വേഷണത്തിന് രാമനെ സഹായിക്കാമെന്ന് സുഗ്രീവനും അഗ്നിസാക്ഷിയായി സഖ്യം ചെയ്ത് ഭാവി കാര്യങ്ങൾ ചർച്ച ചെയ്യുന്നു र्यां त्वल् सबर्यां शबर्याम् इद्मैरिद्धे हव्यवद्धव्यवाहे हव्यहे हुत्वागायं स्वर्गदायाममायम् बद्धा सानुजस्त्वं ततोगा गुम्भल् साम्भोजाम्भसंप्रेक्ष्य पम्पामम् भोजाक्षी विप्रलम्भात्सकम्पम्भोस्तम्भस्वेदरोमाञ्चमूर्च्छा जृम्भारम्भान् सम्भृतानन्वभूस्तु गुञ्जद्धंसि मञ्जुनादप्रतिश्रुत्पुञ्जं कुञ्जात् कुञ्जमप्यञ्जसाप्त अञ्जत् सीता मञ्जुमञ्जीरगाञ्जे शिञ्जाशङ्गी वञ्चितो वञ्जुलैस्त्वं पञ्चाशुव्या त्वं भणिन्येव दष्ट सञ्चारी हृत्सञ्चिदार्तिप्रपञ्च स्वं चापं च व्यस्मरो लक्ष्मणं च अस्मिन् काले मत्तमातङ्गमल्लप्रेप्सा त्रस्तो दृष्ट्वा वामुभौ भानुसूनुस्तत्वज्ञप्त्यै प्राहिणोद्वायुसूनु सोऽधिप्रीतः प्राप्य धीमान् हनूमान् मेदिष्ठो वां भिक्षुवेशो बभाषे पूत कौयुवां भूमिचन्द्रौ व्यग्रीभूतो विग्रहत्राणमात्रे सुग्रीवोऽस्मिन् ऋष्य कपीन्द्र अद्रौ स्थित्वा तत्त्वजिज्ञासया प्रैषयन् माम् सीम्नाम् त्राता कीर्तिदाम्नां निबन्था स्थेम्ना लोह शौर्यभूम्ना मृगेन्द्र धाम्नां पत्यु विद्या साम्ना अवश्यश्चास्मि नाम्ना हनुमान् वाजोनेन व्याहृता सूनृता इत्याजानान् सानुजश्चानुजानन् भुजाने भुजा पूजितोभानुजेन व्याजोनेन व्यातनोऽस्तेन सख्यम् तन्वद्यासाद्याग्रजं ते निहन्याम् अन्विष्यानि भूमिकन्यां विन्यस्याग्रे वह्निमन्योन्यमेवं धन्यं मन्यावोचधुर्दत्तहस्तौ मुक्ते दत्त ते भूषणे भूमिपुत्र्या मुग्धे क्वासीत्यादिमूर्च्छत्प्रलापम् उत्साहेनातीतरद्भानुजस्त्वाम् उक्त्वा हे वा स्वाग्रजस्य वृत्तं तत्र वर्तिष्यमाणे कृत्येऽप्युद्यन्निश्चया वृष्यमोगे सुग्रीवस्त्वं चान्वितौ लक्ष्मणाद्य अग्रेस्यास्त्वं ध्यायतां सङ्गमेश